अस्तु प्रार्थनाश्लोकैः आरभामहे। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अस्तु सर्वेषां कृते स्वागतम् अस्मिन् वर्गे। अद्य वयं शत्रुप्रत्ययस्य पठनम् अनुवर्तयामः। ततः परम् एकः मुख्यः अंशः द्रष्टव्यः यथा पूर्वम् उक्तवान्। अस्तु स्क्रीन् शेर् आरम्भं करोमि। अस्तु गतकक्षायां स्क्रीन् दृश्यते किल? अस्तु गतकक्षायां वयं शत्रुप्रत्यय रूपाणि दृष्टवन्तः आस्म। तत्र पुल्लिङ्गे कथं भवति रूपं, नपुंसकलिङ्गे कथं भवति रूपम् इति दृष्टवन्तः, परन्तु स्त्रीलिङ्गे एतावत्पर्यन्तं तावत् न दृष्टवन्तः। अतः इदानीं त्रिषु लिङ्गेषु शत्रुप्रत्ययस्य रूपाणि कथं भवन्ति इति प्रथमं पश्यामः। अस्तु प्रथमं पुल्लिङ्गे। पुल्लिङ्गे पुल्लिङ्गे पट् इति धातुं स्वीकुर्मः। तस्य पुल्लिङ्गे प्रथम एकवचनरूपं किम्? पठति। शत्रुप्रत्ययस्य प्रथमा विभक्ति एकवचनरूपं पठन्। अस्तु एतत् रूपं कथं जानीमः? किं द्रष्टव्यं? पठन् इति कथं जानीमः? प्रथम पुरुष एकवचनं बहु प्रथम पुरुष बहुवचनं। प्रथम पुरुष बहुवचनं द्रष्टव्यं। लिङ्गं रूपं इव तीन निष्कास्य। एवम् अहं लिखामि अत्र। लिङ्गं रूपं कस्य सादृश्यं भवति? पुल्लिङ्गे पठन् इति रूपं प्रथमपुरुषस्य बहुवचन रूपे ति इति निष्कासयामः। आम् ति इति निष्कास्य एवं रूपं सिद्ध्यति। पठन्ति इति अस्ति, तत्र इन्ति इति त्यजामः चेत् पठन् इति रूपं सिद्ध्यति। इदानीं केषाञ्चन धातूनाम् अन्ते ति नास्ति। अन्ते अत्र नकारः नास्ति। अहं वदामि, दा इति धातुः अस्ति। तस्य प्रथम बहुवचन रूपं किम्? बहुवचन ददति। अस्तु ददति। इदानीं नकारः नास्ति, अतः शत्रान्तरूपं किं भवति? ददत् इति भवति।
अत्र नकारः नास्ति चेत् तकारः एव अस्ति अत्र ददन् इति नास्ति ददत् इति रूपं विशेषतया एतत् स्मर्तव्यम् अभ्यासान् कुर्मः अधः अस्ति अभ्यासः अस्तु पुल्लिङ्गे एवं यत्र इन्ति इति अस्ति तत्र नकारः अन्ते अस्ति पुल्लिङ्गे परन्तु यत्र ति एव अस्ति तत्र तकारः एव वस्तुतः अत्रापि प्रातिपदिकं पठत् एव परन्तु पुल्लिङ्गे प्रथम एकवचनरूपं पठन् इति अत्र ददत् इति इदानीं नपुंसकलिङ्गे तस्य रूपं किं पट् इति धातोः नपुंसक शत्रान्तरूपं किं पठत् शत्रान्तरूपं पठत् एवं एतत् जगत् शब्दवत् रूपाणि भवन्ति एतस्य अपि वयं प्रथमा बहुवचनरूपमेव पश्यामः तत्र यथा पुल्लिङ्गं तत्र नकारः नास्ति तस्मिन् स्थाने तकारः अतः पठन्ति इति चेत् पठत् तथा एव रूपं ददति इत्यस्य अपि ददत् एव रूपं ददत् एव नपुंसकलिङ्गे अपि रूपं परन्तु रूपाणि भिन्नानि भवन्ति इत्युक्ते एकवचने एव ददत् ददत् इति अस्ति परन्तु द्विवचने बहुवचने भिद्यते अत्र ददत् इति पुल्लिङ्गशब्दस्य प्रथमविभक्ति रूपाणि कानि ददति ददन्ति ददति ददन्ति पुल्लिङ्गे ददत् ओके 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 ददतौ ददन्तौ ददतः उत्तमम् अस्तु नपुंसके ददत् ददति ददते ददते ददामि ददति ददन्ति ददत् ददति ददन्ति उत्तमम् एवं रूपाणि भवन्ति अस्तु नपुंसके पुल्लिङ्गे इदानीं स्त्रीलिङ्गे स्त्रीलिङ्गे अत्र प्रथमा बहुवचनम् इति उक्तवान् अत्रापि प्रथमा बहुवचनरूपम् इव एव रूपं भवति परन्तु तत्र पुनः कुत्रापि नकारः अस्ति कुत्रापि नकारः नास्ति अत्र पठन्ति इति अस्ति परन्तु दा धातुः अस्ति चेत् ददति इति अस्ति अस्तु अस्तु अत्र कृ धातुं स्वीकुर्मः कुर्वति कुर्वति इति अस्ति अत्र नकारः तु नास्ति पठन्ति परन्तु कुर्वति कृ धातोः अत्र रूपं किं पुल्लिङ्गे रूपं किं कुर्वन् कुर्वन्ति तत्र तकारः लुप्यते कुर्वन् इत्येव रूपं परन्तु अत्र नकारः नास्ति एतद् कथं जानीमः कः उपायः इत्युक्ते अत्र प्रथमपुरुषस्य एकवचने ति इति अस्ति किल तस्मात् पूर्वं ति पूर्वं ह्रस्व अकारः अस्ति चेत् तर्हि नकारः अस्ति नकारः आगच्छति नो चेत् नकारः नास्ति अत्र पठन्ति क्षम्यतां पठति इति रूपं स्वीकुर्मः
अत्र ति इत्यस्मात् पूर्वं ह्रस्वाकारः पट् ति पठति अत्र ह्रस्वाकारः अस्ति चेत् नकारस्य आगमनम् अस्ति, अतः पठन्ति इति रूपं। नो चेत् अत्र करोति करोति, अत्र ओकारः अस्ति, अकारः ह्रस्वाकारः नास्ति, अतः कुर्वन्ति नास्ति, कुर्वती एव, कुर्वती एव, कुर्वन् कुर्वत् कुर्वती इति त्रिषु लिङ्गेषु रूपाणि। एतत् स्पष्टं वा? अत्र प्रश्नाः सन्ति वा? रूपाणि एवं भवन्ति। स्त्रीलिङ्गे प्रथम एकवचने, प्रथमपुरुषे एकवचने ह्रस्वाकारः अस्ति ति इत्यस्मात् पूर्वं चेत् नकारः अस्ति, नो चेत् नकारः नास्ति, एवं नियमः। अस्तु, इदानीं किं कुर्मः? अभ्यासान् कुर्मः। अभ्यासान् आरभामहे। अत्र धातूनाम् आवलिः अस्ति, तेषां त्रिषु लिङ्गेषु रूपाणि, शत्रान्त प्रथम एकवचनस्य एव रूपं पर्याप्तं, तानि भवन्तः वदन्तु। अहम् इदानीम् उदाहरणार्थं करोमि। पट्, पट् इत्यस्य, अस्तु, प्रथमं वयं लट् लकारस्य एकवचन बहुवचनरूपं वदामः साहाय्यार्थं। पठति पठन्ति, एवं रूपद्वयम् अस्ति। अत्र बहुवचनरूपम् इव मूलरूपं भवति। अत्र ति इति निष्कासयामः, तर्हि इति पुल्लिङ्गे, स्त्रीलिङ्गे, अस्तु, नपुंसकलिङ्गे पठन्ति इति। अस्तु, प्रथमं वयं पुल्लिङ्गम्, अनन्तरं नपुंसकलिङ्गम्, अन्ते स्त्रीलिङ्गं वदामः। अत्र पठन्ति, अत्र अकारः अस्ति, पट् अति। अस्तु, इदानीम् अहं पृच्छामि, यम् अहं पृच्छामि सः अथवा सा एव कृपया वदतु। इदानीं सूर्या महोदय आगतवती। नमस्ते महोदय, कृपया। लिक् धातुः वर्तमानकाल लट् लकार, लिखति लिखन्ति, लिखन् लिखत् लिखन्ति, लिखन्ति। अत्र नकारः आगच्छति, यतः अत्र अकारः ह्रस्वाकारः ति इत्यस्मात् पूर्वम् अस्ति। अस्तु, इदानीं शारदा महोदय यः अत्र ध्वनिः आगच्छति। अस्तु, चिन्ता नास्ति शारदा महोदय, भवती एव नृत् इत्यस्य धातोः रूपाणि कानि इति वदतु। नृत्यति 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 नृत्यन्ति, नृत्यन् नृत्यत् नृत्यन्ति, नृत्यन् नृत्यत् नृत्यन्ति, नृत्यन्ति। उत्तमम्, उत्तमं, बहु उत्तमम्। अस्तु, हेमा महोदय, कृपया भवती चोर् इति धातोः रूपाणि। चोरयति चोरयन्ति, चोरयन् चोरयत् चोरयन्ति, चोरयन्ति, उत्तमम्। अस्तु, नरेश महोदय, भवान् भू धातोः। भवति भवन्ति, भवन् भवत् भवन्ति, भवन्ति। उत्तमम्, उत्तमम्। अस्तु, भाग्या महोदय, भवती अग्रिमं करोतु।
नी नयति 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 नयतः नयन्ति नयन् नयत् नयन्ति नयन् नयन् नयत् नयत् यत् नयन्ति उत्तमम् अस्तु अत्र पुनः अहं वदामि स्त्रीलिङ्गरूपे यत्र लट्लकारस्य प्रथमपुरुषस्य एकवचने ति इत्यस्मात् पूर्वं ह्रस्व अकारः अस्ति नै अ ति इति अस्ति अत्र ह्रस्व अकारः अस्ति अतः अत्र नकारस्य आगमनम् अस्ति नकारः आगच्छति अत्र अन्ये अस्तु इदानीं वयं पश्यामः क्षिप् इति धातुः अग्रिमं वेङ्कटरामन् महोदय भवान् कृपया वदतु क्षिपति क्षिपन् क्षिपन् क्षिपत् क्षिपन्ति क्षिपन्ति इति त्रिषु लिङ्गेषु उत्तमम् अस्तु अग्रे अनुराधा महोदय नमस्कारः भवती वक्तुं शक्नोति वा अत्र अस् धातोः अस्ति सन्ति then sun I don't know अत्र आम् सत्यं okay sun सन् sun sat and सत् santi santi एवं वा किमर्थम् अत्र नकारः आगच्छति कुत्र द्रष्टव्यम् अत्र एकवचने ति इत्यस्मात् पूर्वं ह्रस्व अकारः अस्ति वा ह्रस्व अकारः न अस्ति अतः न आगच्छति नकारः न आगच्छति तर्हि सति सति उत्तमं सति इति रूपम् अत्र अस्ति इति पश्यामः चेत् अस्ति तदेव अत्र अकारः इति नास्ति तर्हि सति एव रूपं बहु उत्तमम् एतद् प्रायः वयं न श्रुतवन्तः स्याम परन्तु इदानीं प्रयत्नं कुर्मः मोहिनी महोदय भवती हन् धातोः रूपाणि जानाति वा न जानामि हैवत् महोदय कोऽपि जानाति वा हन्ति हतः उत्तमं घ्नाति घ्नन्ति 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 उत्तमम् अत्र घातकः हण्टर् इति अस्ति किल तत्र घ इति अस्तु इदानीं रूपाणि कथं मोहिनी महोदय भवती एव वदतु घ्नन् घ्नन् क्षम्यतां घ्नन् हत् I'm guessing हत् किमर्थं हत् I don't know hanti I'm getting sorry gnat sorry gnat then it would be Gnati. no yeah there is nati घ्नति एवं रूपाणि उत्तमं तावदेव अस्तु दा धातोः रूपाणि प्रिया महोदय भवती वदति वा ददाति ददाति ददन्ति ददन् शारदा महोदय कृपया प्रिया महोदय एव वदतु कोऽपि ध्वनिः न श्रूयते
महोदय इदानीं श्रूयते वा? इदानीं श्रूयते। क्षम्यताम्, एकवचनरूपं ददाति, बहुवचनरूपं ददति। अस्तु, ददति। ददन्, ददत्, अपि च ददि। अहं चिन्तयामि दधि स्त्रीलिङ्गरूपम् अहं सम्यक् न जानामि। परन्तु एतद् एवमेव तिष्ठति किल, ददत् ददति ददति, उत्तमं, ददति। अत्र सर्वत्र दद इति यथा बहुवचने अस्ति तथा तिष्ठति, त्रिषु लिङ्गेषु अपि दद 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 एव आगच्छति। अन्ते क्षम्यताम्, अत्र किं ददन् अस्ति वा, अन्यत् अस्ति वा? ददत् पुल्लिङ्गे अपि ददत् अस्ति महोदय न? पुल्लिङ्गे किमर्थं ददत्? प्रिया महोदय वदतु। अहं किञ्चित् विलम्बेन आगतवती महोदय, अहं न जानामि। अस्तु अस्तु अस्तु, चिन्ता नास्ति। अत्र एवं भवति, पुल्लिङ्गे यत्र बहुवचने नकारः अस्ति, अत्र पठन्ति इत्यत्र नकारः अस्ति, अतः पठन् इति रूपं सिद्ध्यति। अत्र दा धातोः ददति इति रूपम् अस्ति, अत्र नकारः नास्ति किल, ददन्ति इति नास्ति, ददति एव। ततः ददत्येव पुल्लिङ्गरूपम्। अस्तु, अत्र रूपाणि ददत् ददतौ ददतः। नपुंसके तु तदेव, सर्वदा तकारः एव आगच्छति, ददत् इत्येव रूपं। स्त्रीलिङ्गे नियमः अस्ति, लट्लकारे प्रथम एकवचने, प्रथमपुरुषे एकवचने ति इत्यस्मात् पूर्वं ह्रस्व अकारः अस्ति वा इति द्रष्टव्यम्। अस्ति चेत् नकारः अस्ति, नास्ति चेत् नकारः नास्ति। अत्र पट् अति इति अस्ति, ह्रस्वाकारः ति इत्यस्मात् पूर्वम् अस्ति, अतः पठन्ति इति। परन्तु कृ धातोः करोति इति अस्ति, कर् ओति, अत्र ह्रस्वाकारः नास्ति, अतः कुर्वति एव, न तु कुर्वन्ति, नकारः नास्ति अत्र। एवं उपायः, स्ट्राटेजीस्। अतः अत्र कथं भवति रूपं? ददत् एव, ददत् ददत् ददति। अत्र इन् इति नास्ति, अतः ददत् एव रूपम्। उत्तमम्। अग्रे शैलजा महोदय, भवती कर्तुं शक्नोति वा? तनोति तन्वन्ति। तनोति तन्वन्ति, उत्तमम्। तनोति तन्वन्ति, तत्र किं भवति इति? Tun is to become thin? Protect. No, to increase. To increase. सम्यक् सम्यक्। अत्र तन् इति to increase, to spread, to stretch. अत्र बहुषु स्तोत्रेषु एतद् शृणुमः। अत्र उदाहरणार्थं किं बर्थडे साङ्ग् शं तनोतु ते, अत्र आगच्छति किल, शं तनोतु ते, ते इत्युक्ते तुभ्यं, शं तनोतु, शम् इत्युक्ते ऑस्पिशियसनेस, भद्रं, तथा auspiciousness तनोतु, let it spread to you, तथा let it increase for you, तथा। अपि च एतदेव अन्यत्र अपि आगच्छति। भवन्तः शिवताण्डवस्तोत्रम् इति जानीयुः प्रायः। अत्र कुत्र लिरिक्स् सन्ति संस्कृते, अत्रापि बहुत्र आगच्छति। रावणेन रचितं। रावणेन रचितं, सम्यक् सम्यक्। चकारताण्डवं
तण्डताण्डवं तनोतु न शिव शिवं तनोतु न शिव शिवम् तस्मिन्नेव अर्थे नः इति अस्मभ्यम् अथवा अस्माकं अस्तु इदानीं शैलजा महोदया एव वदतु वा अन्ये कोऽपि महोदय एकः प्रश्नः शैलजा महोदय कृते रावण उक्तवती रावणार्थं किं तत्र यदा शिवः सः कैलासं पर्वतं नीत्वा लङ्कां गन्तुम् उद्युक्तः आसन् तदा शिवः तस्य अङ्गुष्ठेन भूमौ किञ्चित् कृतवान् किल तत्र सः पीडितः रावणः अस्तु अहम् एतन् भारं सः अनुभूतवान् तदा सः एषः स्तोत्रं कृतवान् धन्यवादः कदा एतद् अभवत् महोदय सः कैलासपर्वतं लङ्काम् आनेतुम् इष्टवान् अतः सः कैलासपर्वतं उपरि आनेतुं सः प्रयत्नं कृतवान् पार्वती किञ्चित् कम्पमाना आसीत् अतः शिवः तस्य पादं किञ्चित् फोर्स् कृतवान् भूमौ अतः रावणः कैलासपर्वतस्य अधः आसीत् सः किञ्चित् किञ्चित् श्रमम् अनुभूतवान् अस्तु अस्तु बहु उत्तमम् अहम् एतत् पूर्वं न श्रुतवान् धन्यवादः शिवम् उद्दिश्य एतत् श्लोकं रचितवान् वेरी गुड धन्यवादः अहं न जानामि महोदय भवती एव बहु सम्यक् उक्तवती रूपाणि एतत् उपयुज्य एव तन्वन्ती वा तनोति इति अस्ति अतः तन्वती उत्तमं तावदेव बहु उत्तमम् अस्तु भवन्तः सर्वे अवगच्छन्ति किल किमर्थम् एवं रूपाणि अत्र प्रश्नाः सन्ति वा तन्वन्ति न वा तन्वन्ति अत्र तदर्थमेव एकवचनरूपं द्रष्टव्यम् अत्र ति इत्यस्मात् पूर्वं किम् अस्ति तन् ओ ति अत्र ह्रस्व अकारः नास्ति ह्रस्व अकारः अस्ति चेदेव अत्र नकारः आगच्छति नो चेत् नकारः अत्र नास्ति तन्वती एव न तु तन्वन्ति उत्तमम् अस्तु अग्रे परमेश्वरन् महोदय भवान् कृपया अग्रिमं वदतु धन्यवादः करोति कुर्वन्ति कुर्वन् कुर्वति कुर्वन् कुर्वत् कुर्वति कुर्वती उत्तमम् एवं रूपाणि अग्रिमं पुनः एकं मण्डलं गच्छामः नरेश महोदय भवान् कृपया अग्रिमं वदतु क्रीणाति क्रीणन्ति क्रीणन् क्रीणत् क्रीणत् क्रीणाति क्रीणाति क्रीणति एव क्रीणा एव मूलं
क्रीणति न एवमेव तिष्ठति त्रिषु लिङ्गेषु क्रीण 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 अन्ते न्ति अथवा ति इति निर्णेतव्यं तदर्थम् एकवचनं उत्तमं क्रीणन्ति अत्र मूलरूपम् अस्ति अत्र बहुवचने यत् ति इति निष्कासयामः ति इति गत्वा किम् अवशिष्यते क्रीणन् एव अवशिष्यते अतः एवं रूपम् अस्तु अग्रे अनुराधा महोदय भवती जानाति वा ब्रू इति धातोः रूपाणि Brew is to speak, no? Braviti. Brew. I don't know. Form itself, I don't know, sir. चिन्ता नास्ति कोऽपि साहाय्यं करोति वा Braviti, ब्रुवन्ति. Braviti, correct. Braviti, ब्रुवन्ति. उत्तमम् अत्र पश्यामः ब्रू अथवा ब्रू क्षम्यताम् अत्र अहं चिन्तयामि ब्रूते ब्रू उभयपदी अतः आत्मनेपदीरूपमेव अधिकम् अहं दृष्टवती ब्रूते ब्रूते इति तदेव अहं दृष्टवती ब्रवीति ब्रवीति अस्ति किन्तु अहम् अधिकम् आत्मनेपदं रूपमेव श्लोके आगच्छति अस्तु उत्तमम् Is Bruvanti for Bahuvachanam? ब्रुवन्ति ब्रुवन्ति ब्रवीति अस्तु एतदनुसृत्य रूपाणि कानि इति अनुराधा महोदय एव वदतु Braveen, no, Broon, ब्रू वा Bruvan, ब्रुवन् उत्तमम् Bruvan, Bruvat, and Bruvati. Braviti. Bruvati. उत्तमम् Bruvati. ब्रुवति एवं सम्यक् बहु सम्यक् So if it is Atmanepadam, then we have to follow the same method to find out Shanach. तत् अन्यत् इदानीं पश्यामः एतत् समाप्य तत् पश्यामः हेमा महोदय भवती अग्रे नयतु शृणोति शृण्वन्ति एकनिमिषं शृणोति शृण्वन् शृण्वत् शृण्वति शृण्वत् शृण्वति शृण्वति उत्तमम् अग्रे भाग्या महोदय भवती जानाति वा ची प्रथमं तस्य अर्थः कः अर्थः कः Choose, yeah. Chinoti, I know, I don't remember the. Chinvanti. सम्यक् तथैव चिनोति तनोति तन् चिन्वन्ति श्रु अपि तथा एव Okay. Chinvan, Chinvat, Chinvati. चिन्वति एवं रूपाणि बहु उत्तमम् अस्तु एकनिमिषम् मोहिनी महोदय भवत्याः क्रमः इदानीं Is it Shaknoti, Shaknuvanti? उत्तमम् शक्नुवन्ति Shaknuvanti. So, Shaknuvan, Shaknuvat, Shaknoti, Shaknuvati. शक्नुवति उत्तमम् टङ्ग् ट्विस्टर्स् सन्ति परन्तु उत्तमम्
अस्तु अग्रे वेङ्कटरामन् महोदय भवान् करोतु एतत् प्राप्नोति प्राप्नुवन्ति एकनिमिषं क्षम्यतां प्राप्नुवन् प्राप्नुवत् प्राप्नुवति प्राप्तवती न प्राप्त इति नास्ति अत्र प्राप्नु एव प्राप्नुव तथा एव तिष्ठति प्राप्नुवति प्राप्नुवती उत्तमं प्राप्तवती इति तव तु रूपम् प्राप्नुवति प्राप्तवती इति तव तु रूपं सम्यक् अस्तु अग्रिमं नरेश महोदय भवान् एव करोतु कृपया अहम् अत्र अस्तु अत्र ज्ञा एव किल धातुः जानाति जानन्ति जानन्ति जानन् जानत् जानति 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 उत्तमम् अस्तु इदानीम् अग्रिमं शारदा महोदया करोतु यतः सा गृहपाठे एतद् कृतवती क्षम्यताम् अहं गच्छामि अस्तु महोदय चिन्ता नास्ति रुदन्ति रुदन्ति उत्तमं रुदन्ति रुदन् रुदत् रुदन्ति किञ्चित् चिन्तयतु रुदति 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 किमर्थं रुदन्ति इति नास्ति रोदिति प्रथमपुरुष एकवचने अकारः ह्रस्व अकारः नास्ति उत्तमम् उत्तमम् अत्र रोद इति अत्र ह्रस्व अकारः नास्ति अतः नकारस्य आगमः नास्ति रुदति एव उत्तमं धन्यवादः भवती एतद् गृहपाठे कृतवती अस्तु उत्तमम् आमाम् अग्रे सूर्या महोदय भवत्याः क्रमः गृह्णाति गृह्णन्ति क्षम्यतां गृह्णाति गृह्णन्ति गृह्णन् गृह्णत् गृह्णति उत्तमम् उत्तमं बहु उत्तमं सर्वे सम्यक् अवगतवन्तः इति भाति अग्रे मोहिनी महोदय भवती करोतु बन्ध बध्नाति बहु उत्तमं बध्नाति बध्नन्ति एकनिमिषं रूपाणि पश्यामः बध्नन्ति उत्तमं बहु उत्तमं बध्नाति एवम् अस्तु बध्नन् बध्नत् बध्नति बध्नति बहु सम्यक् बहु सम्यक् इदानीं शैलजा महोदय भवती एतत् कर्तुं शक्नोति वा मथति मथन्ति न एवम् अस्ति किल रूपाणि ओ मथनाति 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 मथनम् इति अस्ति किल तद् मथति न वा न
अत्रापि बन्धनम् मनः एव मत्- अस्ति परन्तु बध्नाति एव रूपम् मनः मत्नाति इति मन्मतः मनः मत्नाति इति मन्मतः आम् ओ एवं वा अस्तु उत्तमम् आम् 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 मत्नन्ति मत्नन्ति मत्नन् मत्नत् मत्नति मत्नति मत् इति धातोः कः अर्थः to churn to churn to churn सम्यक् उत्तमम् उत्तमम् क्षीरसागरमथनं क्षीरसागरं मथनम् उत्तमम् अस्तु अग्रिमं किञ्चित् क्लिष्टम् अस्ति अस्तु प्रिया महोदय प्रयतताम् महोदय एतत् अहं चिन्तयामि बिभेति अस्ति अहं बिभेति उत्तमं बिभेति यकार मध्ये आगच्छति अहं विस्मृतवती बिभ्यन्ति अस्तु अत्र पश्यामः भी इति तत् भयं तथा अस्ति किल तत्र बिभ्यति इति बहुवचनरूपं बिभेति बिभ्यति ते सिंहात् बिभ्यति इति अत्र बिभ्यत् बिभ्यत् बिभ्यति उत्तमं बहु उत्तमं सम्यक् एतदेव अत्र प्रश्नाः सन्ति वा बिभ्यन् बिभ्यन् भवन्तः एव चिन्तयित्वा वदन्तु किमर्थम् अत्र बिभ्यत् न तु बिभ्यन् नकारः नास्ति कुत्र नकारः नास्ति ददत् पूर्वं बहुवचने अत्र बहुवचने इन्ति इति नास्ति नकारः नास्ति अतः एवं रूपाणि पुल्लिङ्गे नकारः नास्ति उत्तमम् इदानीं परमेश्वरन् महोदय भवान् जानाति वा हु धातोः रूपाणि कथं भवन्ति जुहोति और जहादि उत्तमम् अस्तु एकनिमिषं जुहोति जुहन्ति जुह्वति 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 अस्तु तर्हि रूपाणि कथं भवन्ति जुह्वत् जुह्वत् और जुह्वति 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 अवगच्छन्ति वा अत्र प्रश्नाः सन्ति वा अस्तु चिन्तयामि एकस्य क्रमः लुप्तः अभवत् हेमा महोदयायाः द्वितीयः क्रमः नागतः हेमा महोदया एव वदतु अन्तिमम् स्वीकरोति स्वीकरोति स्वीकुर्वन्तः बहुवचने स्वीकुर्वन्तः कुर्वन्तः किमर्थं कुर्वन्ति स्वीकुर्वन्ति एव किल लट्लकाररूपं कुर्वन्ति स्वीकुर्वन्ति स्वीकुर्वन् स्वीकुर्वत् स्वीकुर्वती स्वीकुर्वती अत्र ति इत्यस्मात् पूर्वम् ओकारः अस्ति अतः अत्र
ओकारः नकारः नास्ति नकारः नास्ति स्वीकुर्वति एवं रूपाणि अत्र प्रश्नाः सन्ति वा भवन्तः सम्यक् अवगतवन्तः इति अहं चिन्तयामि परन्तु प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु अस्तु किञ्चित् अग्रे सरामः इतोपि अभ्यासाः सन्ति तान् अपि वयं कुर्मः यथा अहं पूर्वम् उक्तवान् अत्र किं व्योमा लैब्स् इति अस्ति किल तस्य अत्रापि पश्यतु महापण्डित रावणराजकृतम् इति कुत्र शिवताण्डवस्तोत्रम् पण्डित रावण राजकृत ओ उत्तमम् उत्तमम् उत्तमं बहु उत्तमम् अस्तु अत्र शिक्षा इति पाठ्यक्रमः अस्ति एतत् बहु उपयोगाय वस्तुतः अहम् एतस्याः एव एकस्याः कक्षायाः मुद्रणमेव गृहपाठरूपेण दत्तवान् अहम् अत्र प्रत्येकं कक्षायाः स्लैड्स् अपि सन्ति भवन्तः लिङ्क् यूट्यूब् वीडियो अपि द्रष्टुम् अर्हन्ति समयः नास्ति चेत् स्लैड्स् एव अपि द्रष्टुं शक्नुवन्ति स्लैड्स् एव अपि सन्ति अहं तस्याः लिङ्क् पूर्वम् अहं दत्तवान् इति चिन्तयामि अस्तु अहं पुनः प्रेषयामि अत्र अस्तु शत्रुप्रत्ययस्य एतावन्तः वर्गाः सन्ति 1 2 3 4 5 5 वर्गाः सन्ति तेषु कानिचन स्लैड्स् अहं कानिचन दृश्यानि अहं स्वीकृतवान् स्वीकृत्य अहम् एकं किञ्चित् लघु स्लैड् डेक् कृतवान् अस्तु एतद् इदानीं वयं पश्यामः अत्र भवन्तः एतत् सम्पूर्णं द्रष्टुं शक्नुवन्ति बहु उत्तमम् अस्ति पश्यन्तु अस्तु अत्र एतद् वयं दृष्टवन्तः तकारान्तः पुल्लिङ्गः पठत् शब्दः पठत् इति पुल्लिङ्ग रूपाणि कथं भवन्ति सप्तसु विभक्तिषु रूपाणि कथं भवन्ति इति पठन् पठन्तौ पठन्तः एवं कोऽपि कृपया एतत् पठतु कोऽपि पठन् अहं पठामि कृपया पठतु सर्वं पठन् पठन्तौ पठन्तः हे पठन् हे पठन्तौ हे पठन्तः पठन्तं पठन्तौ पठतः पठता पठद्भ्यां पठद्भिः पठते पठद्भ्यां पठद्भ्यः पठतः पठद्भ्यां पठद्भ्यः पठतः पठतोः पठतां पठति पठतोः पठत्सु उत्तमम् एवं पुल्लिङ्गे रूपाणि भवन्ति अस्तु स्त्रीलिङ्गे रूपाणि अस्तु नपुंसकलिङ्गे रूपाणि कः पठितुम् इच्छति कोऽपि पठतु पठन्ति पठन्ति वेङ्कटरामन् महोदय भवान् एव पठति पठन्ति पठता पठद्भ्यां पठद्भिः पठते पठद्भ्यां पठद्भ्यः पठतः पठद्भ्यां पठद्भ्यः पठतः पठतोः पठतां पठति पठतोः पठत्सु एतत् सम्बोधनरूपं ये पठति पठन्ति उत्तमम् अत्र पठति पठन्ति लक्षितव्यं यत् प्रथमा द्वितीया तस्याः रूपाणि विद्यन्ते अत्र सर्वं पुल्लिङ्गवत् एव तृतीया आरभ्य पुल्लिङ्गवत् एव रूपाणि भवन्ति प्रथमा द्वितीया तयोः एव रूपाणि विद्यन्ते पठत् पठति पठन्ति पठन् पठन्तौ पठन्तः
बहु सम्यक्, धन्यवादः वेङ्कटरमण महोदय। इदानीं मोहिनी महोदय भवती स्त्रीलिङ्गरूपाणि पठतु। पठन्ति पठन्ति पठन्त्यौ पठन्त्यः हे पठन्ति हे पठन्त्यौ हे पठन्त्यः पठन्ति पठन्तीं पठन्त्यौ पठन्तीः पठन्त्या पठन्तीभ्यां पठन्तीभिः पठन्त्यै पठन्तीभ्यां पठन्तीभ्यः पठन्त्याः पठन्तीभ्यां पठन्तीभ्यः पठन्त्याः पठन्त्योः पठन्तीनां पठन्त्यां पठन्त्योः पठन्तीषु। अस्तु, अत्र प्रश्नाः सन्ति वा? अत्र अवधेयं हे पठन्ति इति सम्बोधनरूपे अत्र ह्रस्व इकारः नदी शब्दवत् एव हे नदी इत्येव अस्ति किल। यद्यपि प्रातिपदिके दीर्घ इकारः अस्ति तथापि सम्बोधन एकवचनरूपे ह्रस्वाकारः एव अस्ति। यथा सरस्वती नमस्तुभ्यं तथा न तु सरस्वती नमस्तुभ्यं, यतः तत्र सम्बोधनरूपम्। अस्तु, यदि वयं प्रथम एकवचनस्य रूपं जानीमः तर्हि सर्वस्यापि रूपाणि प्रायेण जानीमः एव। अत्र ददति इति स्वीकुर्मः चेत् तथा एव ददति ददत्यौ ददत्यः ददतीं ददत्यौ ददतीः तथा एव। नकारः कदापि न आगच्छति, एवं रूपाणि। तथा एव पुल्लिङ्गे नपुंसकलिङ्गे अपि। अत्र रूपेषु प्रश्नाः सन्ति वा? सुलभमेव इति चिन्तयामि। अस्तु, तर्हि इतोपि अभ्यासान् कुर्मः। अत्र फिल इन द ब्लैंक्स, रिक्तस्थानानि पूरयन्तु। अत्र एकं दत्तमस्ति, तद् उपयुज्य अत्र रूपं किम् इति वक्तव्यम्। अस्तु, पुनः आरभामहे। शारदा महोदया एव आरभताम्। एतद् कथं भवति? अर्तिका गीतं शृण्वन्ति नर्तितवन्तः। शृण्वन्ति नर्तितवन्तः। शृण्वति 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 शृण्वन्ति शृणोति। ओके ओके, शृणोति। सो शृण्वति नर्तितवन्। परन्तु अत्र वचनं किं? शृणोति नर्तिका गीतं नर्तकाः बहुवचने। ओके, नर्तकाः गीतं शृण्वन्ति बहुवचनं। सो नर्तकाः गीतं शृण्वन्तौ शृण्वन्तः। इस् इट्? गीतं स्त्रीलिङ्गे स्त्रीलिङ्गे शृण्वन्ति। ओके ओके, क्षम्यताम्, अत्र पुल्लिङ्गे एव क्षम्यताम्। नर्तका गीतं शृण्वति। न क्षम्यताम्, अत्र पुल्लिङ्गे एव नर्तितवन्तः। शृण्वत् गीतं शृण्वन्तौ what is that? गीतं शृण्वन्तः। नर्तकाः गीतं शृण्वन्तः नर्तितवन्तः। उत्तमम् उत्तमम्, शृण्वन्तः इति उत्तमम्। अग्रिमं हेमा महोदय भवती करोतु। छात्राः रुदन्तः पाठं लिखितवन्तः। छात्राः रुदन्तौ रुदन्तः। रोदिति
रुदन्तः उत्तमं भाग्या महोदय भवती करोतु तृतीयं Must be very small children. भक्ताः जपं कुर्वन्तः आनन्दम् अनुभवन्ति जपं कुर्वन्तः आनन्दम् अनुभवन्ति उत्तमम् अग्रे मोहिनी महोदय भवती करोतु अर्चकाः तीर्थं अर्चकाः तीर्थं ददन्तः उपविष्टवन्तः सन्ति किञ्चित् चिन्तयतु रूपं कथं भवति अर्चकाः सो प्लूरल् रैट् ददन् ददन्तौ ददतौ ददतः अत्र नकारः तु नास्ति बहुवचनरूपे अतः ददन् इति नास्ति उत्तमम् महोदय एकः प्रश्नः ददत् शब्द जगत् शब्दवत् वा न जगत् इति नपुंसकलिङ्ग अत्र मरुत् शब्दवत् मरुत् आम् आम् अस्तु धन्यवादः मरुत् मरुतौ मरुतः तथा अस्तु सूर्या महोदय भवती अग्रिमं करोतु विद्यार्थिनः शिक्षकेभ्यः बिभ्यतः गृहपाठं समापितवन्तः बिभेति बिभ्यति नकारः नास्ति बिभ्यतः उत्तमं बिभ्यतः गृहपाठं समापितवन्तः अस्तु अस्तु परन्तु वयं तथा न कुर्मः अनुराधा महोदय भवत्याः क्रमः अभिमानिनः पक्षस्य ध्वजम् आपणेषु बध्नति अग्रे गतवन्तः व्हाट इज द मीनिंग अभिमानिनः पक्षस्य ध्वजम् आपणेषु अग्रे गतवन्तः कः अर्थः अभिमानिनः कोऽपि the followers of the party they are tying the flag of the thing and they are marching ahead just agre gatavantah bhagnanti political some party सम्यक् सम्यक् पक्षस्य इत्युक्ते पोलिटिकल् पार्टी फ्लाग् ध्वजम् election time no so election time no अस्तु बध्नन्ति इत्युक्ते टैयिङ्ग् बध्नन्तौ बध्नन्तः सो बध्नन्तः उत्तमं बध्नन्तः उत्तमं the previous बिभ्यतः I didn't understand how it became विद्यार्थिनः शिक्षकेभ्यः बिभ्यत् no correct na I will sit and think later satyam atra somebody I mean there's a lot of noise so my children sorry sorry okay बिभेति बिभ्यति बहुवचन रूपं बिभ्यति अतः नकारः नास्ति बिभ्यत्येव एकवचनं बिभ्यतः इति बहुवचनरूपम् उत्तमम् अस्तु अग्रे कः प्रिया महोदय भवती करोतु कार्यं कर्तुं डैश् अपि तूष्णीं स्थितवान् अत्र षट् शब्दाः सन्ति एतेषु उचितं चित्वा अत्र रिक्तस्थानं पूरयतु सः कार्यं कर्तुं जानन् अहं चिन्तयामि सः कार्यं कर्तुं जानन् अपि तूष्णीं स्थितवान् अस्तु जानन् इति सम्यक् एव परन्तु अत्र अहं चिन्तयामि अन्यत् अस्ति शक्नोति
शक्नुवन् अस्तु शक्नुवन् अपि प्रिया महोदय एव वदतु। सः कार्यं कर्तुं शक्नोति शक्नोन् अपि तूष्णीं बहुवचनरूपं शक्नुवन् अपि तूष्णीं स्थितवान्। उत्तमं कार्यं कर्तुं शक्नुवन् अपि तूष्णीं स्थितवान्। उत्तमम्। अग्रे अस्तु अहं विस्मृतवान्। शैलजा महोदय भवती एव एतत् अत्र जानन् अपि शङ्करः प्रादेशिकभाषां जानन् अपि स्वभाषया एव उत्तरितवान्। शङ्करः प्रादेशिकभाषां जानन् अपि स्वभाष एतस्य कः अर्थः? प्रादेशिकभाषां जानन् अपि लोकल् डायलेक्ट् प्रायः इदानीं मलयालदेशे अस्ति, सः मलयालं जानाति किन्तु संस्कृते एव वदति। प्रादेशिकभाषा लोकल् डायलेक्ट्। उत्तमं। जानन् अपि उत्तमम्। उत्तरितवान् धातु किम्? उत्तरितवान् धातुः उच्चारणं तदेव उत्तरम् उत्तरति उत्तिति उपसर्गः। उत्तरम् एतस्मिन् शब्दात् आगतम्। To answer to give reply. उत्तरं दत्तवान् अपि सम्यक् एव। सुलभवाक्यम्। अस्तु परमेश्वरन् महोदय भवान् एतत् वदतु। सर्वेषः नूतनान् अनुभवान् कार्यश्रेण्याम् अग्रे गतवान्। अहं न जानामि कः क्रियापदम् अस्ति। परन्तु तस्य अर्थः कः? सर्वेषः इति एकः कोऽपि नूतनान् अनुभवान् किमपि कृत्वा प्राप्नुवन्तः एकवचनं सर्वेषः नूतनान् अनुभवान् प्राप्नुवन् कार्यश्रेण्याम् अग्रे गतवान्। उत्तमं। प्राप्नुवन् उत्तमम्। अस्तु अग्रे सूर्या महोदय भवती एतत् करोतु। एतत् किम्? पङ्कः दण्डं गृह्णाति गृह्णन्ति गृह्णुवन् मार्गे चलति। किमर्थं गृह्णुवन्? गृह्णाति गृह्णुवन्ति गृह्णन्ति गृह्णाति गृह्णन्ति कुत्र किमपि कृतवन्तः किल? अत्र गृह्णन् मार्गे चलति। उत्तमं। यद्यपि लेखने हकारः प्रथमम् आगच्छति अनन्तरम् अनुनासिकवर्णः अस्ति, तथापि उच्चारणसमये गृह्णन् एव वदनीयम्। गृह्णन् इति न ब्रह्मा तादृशमेव एतदपि। ब्रह्मा इति न किल? ब्रह्मा बहु सम्यक्। अत्र महोदय वदति एवमेव लिखामः, तथापि उच्चारणसमये गृह्ण इत्येव वदामः। नकारस्य एव उच्चारणं प्रथमं श्रूयते। एवमेव ब्रह्मा इति न वदामः, ब्रह्मा इत्येव प्रायः वदामः। अस्तु एतद्
जानीमि उत्तमं धन्यवादः शैलजा Vanihi, like we won't say vani, vani. सर्वदा पञ्चमवर्णः अस्ति चेत् तदेव हकारात् अनन्तरं वर्गीय पञ्चमवर्णः अस्ति चेत् तदेव प्रथमम् उच्चारणं भवति अनन्तरमेव हकारस्य उच्चारणम् अनुनासिकवर्णः अस्ति चेत् तस्य उच्चारणं प्रथमम् अनन्तरं हकारस्य उच्चारणम् एवं वा तर्हि अत्र प्रह्लादः इति लकारः अनुनासिकः नास्ति किल परन्तु मम प्रश्नः अस्ति एतद् कथम् उच्चारणीयं प्रह्लादः एव अत्र ला इति अनुनासिकवर्णः नास्ति पञ्चमवर्णः अस्ति चेत् तद् अनुनासिकवर्णः अत्र लकारः अत्र अनुनासिकलकारः नास्ति अनुनासिकलकारः नास्ति अस्तु अस्तु उत्तमम् भगिनी यथा भवती उक्तवती तत् सम्यक् एव परन्तु इदानीं काले बहुषु संस्कृतभारती मध्ये सर्वे वदति गृह्णातु वह्नि ब्रह्मा एतदेव पाणिनीयसूत्रं कोऽपि अस्ति नास्ति अतः भ्रमः जातः एतत् सर्वे शब्दस्य आम् अस्ति अहं न जानामि सूत्रं किम् इति मम शिक्षकः उक्तवान् इदानीं परन्तु वयमपि we were also taught like that. I mean, not in the detail, but pronunciation was this way. Yeah, pronunciation, like especially when you do Vedic chanting, say like this, Brahma, or you know, one, So I was too young to question, but this is how I was taught. This is how it is taught. 55 years back. So I mean, we were too young, 60 years back. But this is how we learned. We didn't question it. The her is said later. That's how we were taught is, though it is written first, you say it later. That's how we were taught. We didn't know this rule. But when we do our Vedic chanting, that's how they teach us. उत्तमम् उत्तमम् अत्र पाणिनीयसूत्रम् एतस्य कृते नास्ति इति मन्ये यतः एतद् शिक्षाशास्त्रे शिक्षाशास्त्रे अस्ति अष्टाध्यायी मध्ये नास्ति शिक्षा सत्यं शिक्षाशास्त्रेषु एव उच्चारणविधयः अभिहिताः सन्ति वस्तुतः अस्माकं पूर्वतनवर्गस्य स्नातकोत्सवे ड्यूरिङ्ग् आर् ग्राजुयेशन् सेरेमनी एकः पण्डितः आगत्य अत्र शिक्षाशास्त्रविषये सः व्याख्यानं कृतवान् भवन्तः स्मरन्ति वा इति न जानामि परन्तु तत्र यूट्यूब् मध्ये अस्ति सः एव उच्चारणस्य विषये कानिचन अन्यानि विषयान् उक्तवान् भवन्तः पुनः आगत्य तत्र गत्वा तस्य मुद्रणं पश्यन्तु अस्तु अग्रे गच्छामः कस्य क्रमः एकनिमिषम् अहं विस्मृतवान् सूर्या महोदय समापितवती वेङ्कटरामन् महोदय भवान् करोतु नर्तकः पादयोः किङ्किणीं किङ्किणी इत्युक्ते किं बध्नाति the dancers their anklets dancers anklets she tying that सम्यक् किङ्किणीं
बध्नन् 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 उत्तमं बध्नन् शीघ्रं धावितवान् उत्तमम् अस्तु अन्तिमं क्षम्यताम् अहं कस्य क्रमः इति विस्मृतवान् कोऽपि एतत् करोतु अन्तिमं कोऽपि करोतु कर्मकरोः कार्यं दोषं दुष्टात् बिभ्यत् कर्मकरः बिभ्यत् एतस्य बहुवचनरूपं किम् बिभ्यति बिभ्यति बिभ्यत् कर्मकरः कार्ये दोषं कृतवान् एकवचने अस्ति एकवचने बिभ्यत् कर्मकरः बिभ्यत् बिभ्यत् इति कर्मकरः इत्यस्य शब्दस्य विशेषणम् अस्तु वयम् अस्मिन् वर्गे प्रथमा विभक्तीनामेव विभक्त्याः एव अभ्यासान् कृतवन्तः तथापि सप्तसु विभक्तिषु एवमेव रूपाणि सन्ति अग्रे किञ्चित् सप्तसु विभक्तिषु मिश्रित अभ्यासान् कुर्मः इदानीम् अस्तु इतोपि सन्ति सप्तसु विभक्तिषु अस्तु वयम् इदानीं कुर्मः समयः अस्ति कः अस्तु शारदा महोदय आरभतां पुनः एतद् अत्र पदद्वयम् अस्ति नृत्यन् इति विशेषणं युवकः इति विशेष्यम् एतद् सप्तसु विभक्तिषु उपयुज्य वाक्यानि पूरणीयानि एवम् अभ्यासः अत्र गायति इति उपयुज्य आरम्भं करोतु गायति नृत्यन् युवकः गायन् न तावदेव गायति एव सम्पूर्णं वाक्यं तावदेव अत्र प्रथमाविभक्तिरूपं तदेव अत्र प्रथमाविभक्तिरूपमेव दत्तमस्ति तथा एव तिष्ठति नृत्यन् युवकः गायति अस्तु भवती एव अग्रिमम् एतत् करोतु नृत्यन् युवकः आह्वय युवकं नृत्यन्तं युवकम् आह्वय उत्तमं नृत्यन्तं युवकम् आह्वय अत्र भवत् शब्दवत् भवान् इति मनसि स्थापयन्तु भवान् इति प्रथम एकवचनरूपमेव विद्यते परन्तु अन्यत् सर्वं तथा एव भवति भवन्तं तथा नृत्यन्तं युवकम् आह्वय उत्तमम् अस्तु वेङ्कटरामन् महोदय भवान् एतद् तृतीयं करोतु शारदा महोदय वेङ्कटरामन् महोदय एव वदतु नृत्यते युवकः उक्तं नृत्यन् युवकः उक्तं नृत्यन्तं युवकः उक्तं विभक्ते नृत्यन्तं नास्ति अत्र का विभक्ति अपेक्षिता अत्र चतुर्थी विभक्ति अत्र कर्मणि प्रयोगः इव इति चिन्तयतु उक्तम् इति इक्तप्रत्ययस्य प्रयोगः नृत्यता युवकः नृत्यता युवकेन
नृत्यता युवकेन उक्तम् उत्तमं नृत्यता युवकेन उक्तम् तत्र नृत्यन् इति युवकस्य विशेषणं यत् लिङ्गं यत् वचनं या च विभक्तिः विशेष्यस्य तल्लिङ्गं तत् वचनं सा च विभक्तिः विशेषणस्य अपि अतः नृत्यता युवकेन उक्तम् उत्तमं भाग्या महोदय भवती एतत् करोतु चतुर्थी विभक्ति नृत्यते युवकाय धनं देहि नृत्यते युवकाय धनं देहि सम्यक् सूर्या महोदय भवती नृत्यते युवकात् किमर्थं बिभेषि पञ्चमी नृत्यतः युवकात् किमर्थं बिभेषि नृत्यतः युवकात् किमर्थं बिभेषि why are you fearing the dancing boy तथा उत्तमं मोहिनी महोदय भवती करोतु अग्रिम इदं नृत्यतः युवकस्य चित्रम् इदं नृत्यतः युवकस्य चित्रम् उत्तमम् उत्तमम् अनुराधा महोदय भवती करोतु एतत् नृत्यति युवके मात्सर्यं मास्तु उत्तमं मात्सर्यम् इत्यस्य कः अर्थः jealousy jealousy fifth case you have to use no usually jealousy is the panchami asuya एवमपि कर्तुं शक्नुमः असूयति अथवा किम् ईर्ष्यते सः एव तस्मै असूयति तत् सत्यं परन्तु noun matsaryam is noun so that is only when we use as the verb you need to look at the case सत्यं सत्यं अत्र मात्सर्यं मास्तु अत्र उत्तमम् अस्तु अग्रिमं मात्सर्यति इति अस्ति चेत् तथा चतुर्थी विभक्ति अस्ति वा भवितुम् अर्हति एकनिमिषं वयं पश्यामः अत्र धातु अस्ति वा धातुः निश्चयेन भवेत् एव किम् इति इदानीं पश्यामः रूपं अस्तु अत्र कोऽपि प्रत्ययः अस्ति मत्सर तस्य कः धातुः noun only मद्यते इति मद् अस्तु न परन्तु एतस्य धातोः भिन्नः अर्थः भवति इति चिन्तयामि यतः तत्र सरः इति अन्ते प्रायः कर्मणि रूपं भवति मद् एवं किमपि परन्तु भिन्नः अर्थः यतः अन्ते सर इति आगच्छति अतः अर्थः परिवर्त्यते सो वी केनाट् यूस् द वर्ब् लैक् दट् इति चिन्तयामि परन्तु अत्र किं नाम धातुः तथा सन्ति अहं न जानामि तथा वयं कर्तुं शक्नुमः वा दृष्ट्वा वदामि अस्तु धन्यवादः परन्तु यत् भवती वदति तत् सत्यमेव यदि अत्र क्रियापदस्य रूपेण आगच्छति तर्हि प्रायः चतुर्थी विभक्ति प्रयोगः एव भवति अस्तु इदानीं हेमा महोदय भवती वदतु एतत् बहुवचन अभ्यासः युध्यन्तः सैनिकाः जयन्ति युध्यन्तः सैनिकाः जयन्ति अस्तु एतदपि करोतु द्वितीयं
युध्यन् युध्यन् युध्यन्तौ युध्यन्तः युध्यन्तं युध्यन्तौ युध्यन्तः सैनिकान् युध्यतः सैनिकान् श्लाघय। अस्तु अत्र एकम् उपायं वदामि। अत्र पुल्लिङ्गे पुल्लिङ्गे पठतः यत् रूपमस्ति तत्र नकारः नास्ति, परन्तु द्वितीया बहुवचनरूपाणि प्रायः पञ्चमी षष्ठी एकवचनरूपे भवन्ति। एतत् मनसि स्थापयन्तु। मनसि अस्तु, उत्तमम् उत्तमम्। अग्रे सूर्या महोदय भवती एतद् करोतु। श्लाघय वा महोदय? श्लाघय समाप्तम्। इदानीम् एतद् तृतीया भवति। युध्यत बहुवचनं। युध्यद्भिः सैनिकैः देशः रक्षितः। अस्तु, युध्यद्भिः सम्यक्। युध्यद्भिः सैनिकः सैनिकेन सैनिकाभ्यां सैनिकैः युध्यद्भिः सैनिकैः देशः रक्षितः। युध्यद्भिः सैनिकैः देशः रक्षितः। टङ्ग् ट्विस्टर् इव एतत् ब्रेन् ट्विस्टर्। उत्तमम्। अस्तु, सन्दीप् महोदयः आगतः। नमस्कारः। भवान् चतुर्थं करोति वा? चतुर्थं युध्यते सैनिकाय नमः। युध्यते सैनिकाय बहुवचने? युध्यते युद्धद्भ्यां युद्धद्भ्यः सैनिकेभ्यः नमः। उत्तमं। युध्यद्भ्यः सैनिकेभ्यः नमः। उत्तमम्। अस्तु, परमेश्वरन् महोदय भवान् एतद् करोतु। उद्यद्भ्यः सैनिकेभ्यः का रक्षति? अर्थं? Who is going to protect? युद्धभ्यः सैनिकेभ्यः कः रक्षति? कः रक्षति? The meaning is not clear. Who is protected? कः रक्षितः? कः रक्षितः maybe. न कः रक्षति? नहीं. What is the meaning? What are they protecting? Who is protecting from the fighting Sainikas? सत्यं। रक्षति। Who will protect us from the fighting warriors? अत्र अस्ति नास्ति, कः अस्मान् रक्षति इति प्रायः अध्याहृतमस्ति। कः अस्मान् रक्षति? Who is protecting? Who protects us from the fighting soldiers? तथा। उत्तमम्। अग्रिमं शैलजा महोदय भवती एतत् करोतु। वीर्यम् अपारम्। युध्यत्सु सैनिकेषु षष्ठी अपि वक्तुं शक्नुमः। सप्तमी अपि सम्यक् एव। युध्यतां सैनिकानां वीर्यम् अपारम् अथवा युध्यत्सु सैनिकेषु वीर्यम् अपारम्। अस्तु अस्तु, उत्तमम्। अत्र यथा वयं दृष्टवन्तः अत्र पश्यन्तु। पठतां तथा युध्यतां तथा युध्यतां सैनिकानां वीर्यम् अपारम् युध्यत्सु सैनिकेषु अस्तु, उत्तमम्। अस्तु, अनुराधा महोदय भवती एतत् समापयतु।
विश्वासं कुर्मः युध्यत्सु सैनिकेषु विश्वासं कुर्मः युध्यत्सु सैनिकेषु विश्वासं कुर्मः उत्तमम् एवम् इतोपि अभ्यासान् अहं गृहपाठरूपेण ददामि अत्र कान्सेप्ट् भवन्तः सर्वे इदानीम् अवगतवन्तः इति मन्ये कथम् एतद् करणीयम् इति अस्माकं शिक्षा इति पुस्तके एतादृशाः बहवः अभ्यासाः सन्ति भवन्तः द्रष्टुं शक्नुवन्ति अहमपि किञ्चित् ददामि एवम् एतेन अस्माकं शत्रुप्रत्ययस्य पठनं समाप्तम् इतोपि प्रयोगविषये इतोपि वयं कुर्मः अग्रिमवर्गे वयं शानच् प्रत्ययस्य पठने प्रविशामः कदा शानच् इति महोदय अत्र युध्यन्तः इति अस्ति तत्र लट्लकाररूपं युध्यति अस्ति वा किम् अत्र लट्लकाररूपं किम् आम् सत्यं युध्यति अस्तु अत्र आत्मने पदी इति दत्तमस्ति तथापि परस्मै अपि निश्चयेन भवति अस्तु प्रायः अत्र एतस्मिन् जालस्थाने नास्ति परन्तु तथापि बहुत्र दृश्यते युध्यति परन्तु एवमेव रूपाणि भवन्ति युध्यति युध्यन्ति तथा धन्यवादः अस्तु इतोपि प्रश्नाः सन्ति वा तर्हि अभ्यासं करणीयम् अभ्यासः करणीयः आम् कुर्मः निश्चयेन कुर्मः अस्तु तर्हि मङ्गलश्लोकम् उक्त्वा विरमामः ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ओम श्री गुरुभ्यो नमः हरिः ओम धन्यवादाः धन्यवादः महोदय धन्यवादः